ॐ नमः शिवाय वन्दे शि शङ्करं वन्दे शम्भूमापतिं सुरं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशुनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदम् वन्दे शिवं शङ्करं वन्दे सर्वजगद्विहारमतुलं वन्देन्द्रकण्डस्विनं वन्दे देवशिखामणिं शशिनिभं वन्दे हरेर्वल्लभं वन्दे, हरे वन्दे क्रूरभुजङ्गभूषणधरं वन्दे शिवं चिन्मयम् वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् वन्दे दिव्यमचिन्त्यमदव्यमहं वन्दार्कदर्पापहं वन्दे निर्मलमादिमूलमनिषं वन्दे मुखध्रंसिनिं वन्दे सत्यमनन्तमध्यामभयं वन्दे दिशान्तकृतिं वन्दे भक्तजनाश्रयं च वरदम् वन्दे शिवं शङ्करम् वन्दे भूरदमम्बुजाक्षविशिखं वन्दे श्रुतिकोर्घोटकं वन्दे शैलसरासनं फणिगुणं वन्देभ्रितुणीरकं वन्दे, वन्दे पद्मदसारिधिं पुरहरं वन्दे महाभैरवं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् वन्दे पञ्चमुखाम्बुजत्रिनयनं वन्दे ललाट्यक्षणं वन्दे वोमगतं जटासत् मुकुटं चन्द्रात्कगङ्गाधरं वन्दे भस्मकृतत्रिपुण्डनितनं वन्दे अस्तमूर्तात्मकं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे कालहरं हरं विषधरं वन्दे मृढं दुर्जुतिं वन्दे सर्वगतं दयामृतनिधिं वन्दे नृसिंहपाहं वन्दे विप्रसुराचिताङ्घ्रिकमलं वन्दे वागाक्षवपहं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे मङ्गलराजात्ताद्रिनिलयं वन्दे सुराधीश्वरं वन्दे शङ्करमप्रमेयमतुलं वन्दे यमद्वेषिणं वन्दे कुण्डलिराजकुण्डधरं वन्दे सहस्राननं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे हंसमतीन्द्रियं मरहरं वन्दे निर्विरूपक्षणं वन्दे भूतगणेशमव्यय महं वन्दे अर्धराजप्रदं वन्दे सुन्दर सौरभेयगमनं वन्दे तृशूलन्धरं वन्दे भक्तजनाश्चयं च वरदं वन्दे शिवं शङ्करं वन्दे सूक्ष्मनन्तमध्यामभयं वन्दे अन्धकारमहापहं वन्दे रावणनन्देभृगिविनटम् वन्दे सुपन्नावृतं वन्दे शैलसुतार्धभागवपुषं वन्दे भयं द्रम्भकं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे पावनमात्मराम्भविभवं वन्दे महेन्द्रेश्वरं वन्दे भक्तजनाश्रमरतरं वन्दे नताभीष्टरम् वन्दे चाङ्गसुताम्बिकेशमनिशं वन्दे त्रिशूलायुधं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे शिवं शङ्करं ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय